हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओं नवग्रहसूक्तम्। ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेना देवो याति भुवना विपश्यन् अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदाम् निष्कृतो यज्ञियं भागमेतुरायस्पोषा यजमानस्य सन्तु कद्रुद्राय प्रचेतसे मीढुष्टमाय तव्यसे वोचेमसन्तमगुं हृदे। ॐ अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः। ॐ आप्यायस्व समेतु ते विश्वतः सोमवृष्णियं भवावाजस्य सङ्गथे अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषजा अग्निं च विश्वशम्भुवमापश्च विश्वभेषजीः गौरीर्मिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन्। ॐ अधिदेवता प्रत्येवता सहिताय सोमाय नमः। ॐ अग्निर्मूर्धादिवः ककुत्पतिः पृथिव्या अयम् अपागुं रेतागुं सिजिन्वती स्योना पृथिवी भवान् रुक्षरा निवेशनी यच्छा नः शर्म सप्रथाः क्षेत्रस्य पतिना वयगुं हितेनेव जयामसि गामश्वं पोषयित्वा इत्वासनो मृडातीदृशे। ॐ अधिदेवता प्रत्यधिदेवता सहिताय अङ्गारकाय नमः। ॐ उद्बुद्ध्य स्वाग्ने प्रतिजागृह्येनमिष्टा पूर्ते सगं सृजेथा मयं च पुनः कृण्वग्स्त्वा पितरयुवान्वादागुं सीत्वयि तन्तुमेतम् इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् समूढमस्य पागुं सुरे विष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोस्नप्रेस्तो विष्णोस्यूरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा। ॐ अधिदेवता प्रत्यधिदेवता सहिताय बुधाय नमः। ॐ बृहस्पते अतियदर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु यद्दीदयच्च वसत्त प्रजात तदस्मासु द्रविणन्देहि चित्रम् इन्द्रमरुत्व इह पाहि सोमय्यथाचार्याते अपि वस्तु तस्य तव प्रणीति तव शूरशर्मन्नाभिवासन्ति कवयस्सु यज्ञाः ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह स बुध्निया उपमा अस्य विष्टाः सतश्च योनिमसतश्च विवः। ॐ अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः। ॐ प्रभः शुक्राय भानवे भरद्वं हव्यं मतिं चाग्नये सुपूतं यो दैव्यानि मानुषा जनुगुंषि अन्तर्विश्वानि विद्मना जिगाति शुक्रन्ते अन्यद्यजतन्ते
अन्यद्विरूपे अहनीत्यौरिवासि विश्वाहि माया अवसि स्वधावो भद्राते पूषन्निहरातिरस्तु इन्द्राणि मासु नारिषु सुपत्नीमहमश्रवम् न ह्यस्या अपरञ्च न जरसा मरते पतिः इन्द्रं वो विश्वतस्परिहवामहे जनेभ्यः अस्माकमस्तु केवलः ॐ अधिदेवता प्रत्यधिदेवता सहिताय शुक्राय नमः ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शम्योरभिश्रवन्तु नः शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः संवातो वात्वरपापश्रितः प्रजापते स्नत्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयग्स्यामपतयो रयीणाम् इमं यमप्रस्तरमाहि सीदाङ्गिरोभिः पितृभिः संविदानः आत्मा मन्त्रा कविशस्तावहन्त्वेना राजन् हविषामादयस्व ॐ अधिदेवता प्रत्यधिदेवता सहिताय शनैश्चराय नमः ॐ कयानश्चित्र ॐ कयानश्चित्र आभुवदूती सदा वृधः सखा कया सचिष्टया वृता आयङ्गौः पृश्निरक्रमीदसनन्मातरं पुनः पितरं च प्रयन्सुवः यत्ते देवी निर्वृतिरा बबन्धदामग्रीवा स्वविचथ्यम् इदन्ते तद्विश्याम्यायुषो न मध्यादथा जीवः पितमद्दि प्रमुक्तः ॐ अधिदेवता प्रत्यधिदेवता सहिताय राहवे नमः ॐ केतु कृण्वन्न केतवेपेशो मर्या अपेशसे समुषद्भिरजा यथाः ब्रह्मा देवानां पदवीः कवीनां ऋषिर्विप्राणां महिषो मृगाणां श्येनो गृद्रान्नागस्वधितिर्वनान्नागुं सोमः पवित्रमत्येतिरेभन सचित्रचित्रं चितयन् तमस्मे चित्रक्षत्रचित्रतमौ वयोधाम् चन्द्रं रयिं पुरुवीरं बृहन्तं चन्द्रचन्द्राभिर्गृणते युवस्व ॐ अधिदेवता प्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः ॐ आदित्यादिनवग्रहदेवताभ्यो नमो नमः ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् गौरीर्मिमाय सलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन् ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ